अष्टौ देवा वसवः सौम्यासः चतस्रो देवी मचधा स्रविष्टाः ते यज्ञं वान्दुरजसः पुरस्ताधे संवत्सरीणाहम् अमृतज्ञः स्वस्ति यज्ञं यप्पान्दु वसवः पुरस्ताधे दक्षिणधो भयन्धुस्रविष्टाः पुण्यन्नक्षत्रमभिसंविशामा मानो अराधितगं साघन्ये अष्टौ देवा वसवः सौम्यासः चतस्रो देवी मचधा स्रविष्टाः ते यज्ञं वान्दुरजसः पुरस्ताधे संवत्सरीणाहम् अमृतज्ञः स्वस्ति यज्ञं यप्पान्दु वसवः पुरस्ताधे दक्षिणधो भयन्धुस्रविष्टाः पुण्यन्नक्षत्रमभिसंविशामा मानो अराधितगं साघन्ये अष्टौ देवा वसवः सौम्यासः चतस्रो देवी मचधा स्रविष्टाः ते यज्ञं वान्दुरजसः पुरस्ताधे संवत्सरीणाहम् अमृतज्ञः स्वस्ति यज्ञं यप्पान्दु वसवः पुरस्ताधे दक्षिणधो भयन्धुस्रविष्टाः पुण्यन्नक्षत्रमभिसंविशामा मानो अराधितगं साघन्ये अष्टौ देवा वसवः सौम्यासः चतस्रो देवी मचधा स्रविष्टाः ते यज्ञं वान्दुरजसः पुरस्ताधे संवत्सरीणाहम् अमृतज्ञः स्वस्ति यज्ञं यप्पान्दु वसवः पुरस्ताधे दक्षिणधो भयन्धुस्रविष्टाः पुण्यन्नक्षत्रमभिसंविशामा मानो अराधितगं साघन्ये अष्टौ देवा वसवः सौम्यासः चतस्रो देवी मचधा स्रविष्टाः ते यज्ञं वान्दुरजसः पुरस्ताधे संवत्सरीणाहम् अमृतज्ञः स्वस्ति यज्ञं यप्पान्दु वसवः पुरस्ताधे दक्षिणधो भयन्धुस्रविष्टाः पुण्यन्नक्षत्रमभिसंविशामा मानो अराधितगं साघन्ये वसुभ्यः स्वाहा सविष्टाभ्यः स्वाहा अग्राय स्वाहा वरीत्यै स्वाहा मम सविष्टा नक्षत्र जन्मवशात् संभावित समस्तदोषान्नाशय नाशय सर्वकार्यानुकूलं प्रयच्छ सकलशत्रूनुच्चाटयोच्चाटय सविष्टा नक्षत्रदेवताभ्यः वसुभ्यो नमः।